కృష్ణం వందే జగద్గురం ఓం నమ శివాయ ఈరోజు ఒక చక్కని మహిమాన్వితమైన సకల సర్వాత్ర విజయం కలిగించే శుభం కలిగించే స్తోత్రం ఇది పూర్తిగా వినండి పూర్తిగా విని చక్కగా నేర్చుకోండి దేవరాజ సేవ్యమాన పావనా పంకజం వ్యాలయజ్ఞ సూత్రమిందు శేఖరం కృపాకరం బృంద వృంద దిగంబరం काशिकापुरादिनादकालभैरवं भजे बानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमिप्सिता दधायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनादकालभैरवं भजे शूलठङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुरादिनादकालभैरवं भजे भक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थिरं समस्तलोकविग्रहं निक्वनान्मनोज्ञहेम किङ्किनीलशात्करं काशिकापुरादिनादकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुसर्मधायकं विभुं स्वर्णवर्णकेशपाशोभिताङ्गनिर्मलं काशिकापुरादिनादकालभैरवं भजे रत्नपादुकप्रभाविरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालधंष्टभीषणं काशिकापुरादिनादकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकादरं का काशिकापुरादिनादकालभैरवं भजे भूतशङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुम् नीतिमार्गकोविदं पुरातनं जगत्प्रभुं काशिका पुरादिनादकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनं कोपतापनाशनम् ते प्रयन्ति कालभैरवाङ्घृसन्निधिं ध्रुवम् इति श्रीशङ्कराचार्यकृतकालभैरवाष्टकं सम्पूर्णं कालभैरवाष्टकं सम्पूर्णमण्डी प्लीस् सब्स्क्रैब् मै चानल् प्लीस् सपोर्ट् मि ओम् नमः शिवाय